ॐ श्री गणेशाय नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री गणेशाय नमः। ॐ श्री गणेशाय नमः। वन्दे सिद्धिविनायकं देवं भक्तानुग्रहकररकं सर्वविघ्नहरं शान्तं सर्वसौख्यप्रदायकम् लम्बोदरं महावीरम् एकदन्तं कृपानिधिं मोदकप्रियमीशानं भजेऽहं गणनायकम् गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशाय स्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। गौरीपुत्रं दयासिन्धुं शिवानन्दप्रवर्धनं भक्तरक्षापरं नित्यं वन्दे विघ्नविनाशनम्। सिद्धिबुद्धिप्रदातारं विद्याविजयदायकम् मङ्गलं मङ्गलाधारं नमामि गणनायकम्। इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम्। त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव। करुणासागरं देवं भक्ताभीष्टप्रदायकं विघ्नराजं महाप्राज्ञं वन्देऽहं गणनायकम्। चतुर्भुजाय चन्द्रार्धवलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वरदाय वरदाभयहस्तिने विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। रक्तपुष्पप्रियं देवं रक्तचन्दनलेपनम् रक्ताम्बरधरं शान्तं भजे सिद्धिनायकम्। यस्य स्मरणमात्रेण विघ्नाः सर्वे प्रणश्यति तं वन्दे गजहस्त्रं तु भक्तानाहितकारकम्। मङ्गलं मङ्गलाधारं मङ्गलानां प्रदायकम् मङ्गलेशं महादेवं नमामि गणनायकम्। भक्तवत्सलमाद्यं तं विश्ववन्द्यं सनातनम् सर्वसिद्धिप्रदं देवं वन्दे विघ्ननिनाशनम्। प्रमोद
अष्टकमेतत्त्वै महागणपतिप्रियम् यः पठेत् प्रातरुत्थाय सर्वमङ्गलमाप्नुयात्। श्रीगणेशाय नमस्तुभ्यं सर्वकार्यप्रसिद्धये प्रसीद परमेशानं भक्तानां वरदो भव। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। चिद्गद्याय चिन्दादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चिष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम्। नमो गजमुखश्रेष्ठ नमो विघ्नविनाशिनी नमो भक्तप्रियालेव नमः ज्ञानप्रदायिने। तदीयं चरणं भजन् भक्तानां जीवनं कलां सर्वैरीव दैरश सर्वतो हन्ते नश्यति। नन्वो हरदमस्तुभ्यो निगवन्तनभोस्थिते विहाय तदमस्तुभ्यं सिद्धिवातानमोदमम्। खगाकेयः स्वरैर्लिङ्गं वरीयशं भक्तवत्सलम् तस्य सिद्धिर्भवेच्छीघ्रं सर्वकार्येषु सर्वगं शासौ तमेव विग्रहं सिद्धिविनायकं देवं भक्तानुग्रहकारकं सर्वविघ्नहरं शान्तं सर्वसौख्यप्रदायकम्। लम्बोदरं महावीरम् एकदन्तं कृपानिधिं मोदकप्रियमीशानं भजेऽहं गणनायकम्। गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। गौरीपुत्रं दयासिन्धुं शिवानन्दप्रवर्धनं भक्तरक्षापरं नित्यं वन्दे विघ्नविनाशनम्। सिद्धिबुद्धिप्रदातारं विद्याविजयदायकम् मङ्गलं मङ्गलाधारं नमामि गणनायकम्। इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चिष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव
विघ्नराजं महाप्राज्ञं वन्देऽहं गणनायकम् चतुर्भुजाय चन्द्रार्धवलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वरदाय वरदाभयहस्तिने विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् रक्तपुष्पप्रियं देरं रक्तचन्दनलेपनम् रक्ताम्बरधरं शान्तं भजे सिद्धिनायकम् यस्य स्मरणमात्रेण विघ्नाः सर्वे प्रणश्यति तं वन्दे गजहस्त्रं तु भक्तानाहितकारकम् मङ्गलं मङ्गलाधारं मङ्गलानां प्रदायकम् मङ्गलेशं महादेवं नमामि गणनायकम् भक्तवत्सलमाद्यं तं विश्ववन्द्यं सनातनम् सर्वसिद्धिप्रदं देवं वन्दे विघ्नविनाशनम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलाष्टकमेतद्वै महागणपतिप्रियम् यः पठेत् प्रातरुत्थाय सर्वमङ्गलमाप्नुयात् श्रीगणेशाय नमस्तुभ्यं सर्वकार्यप्रसिद्धये प्रसीद परमेशानं भक्तानां वरदो भव गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् चिद्गद्राय चिन्दादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चिष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम् नमो गजमुखश्रेष्ठ नमो विघ्नविनाशिनी नमो भक्तप्रियालेव नमः ज्ञानप्रदायिने तदीयं चरणं भजन् भक्तानां जीवनं कलां सर्वैव दैरश सर्वतो हन्ति नश्यति नन्वो हरदमस्तुभ्यो मेघवन्दनमुस्तिते विहाय तदमस्तुभ्यं सिद्धिवातानमोदमम् भगाकेयः स्वरैर्लिक्कं मरीयशं भक्तवत्सलम् तस्य सिद्धिर्भविष्यिखं सर्वकायेषु सर्वगं शासं तनेव विग्रहं सिद्धिविनायकं देवं भक्तानुग्रहकारकं सर्वविघ्नहरं शान्तं सर्वसौख्यप्रदायकम् लम्बोदरं महावीरम्
विघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् गौरीपुत्रं दयासिन्धुं शिवानन्दप्रवर्धनं भक्तरक्षापरं नित्यं वन्दे विघ्नविनाशनम् सिद्धिबुद्धिप्रदातारं विद्याविजयदायकम् मङ्गलं मङ्गलाधारं नमामि गणनायकम् इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम् त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव करुणासागरं देवं भक्ताभीष्टप्रदायकम् विघ्नराजं महाप्राज्ञं वन्देऽहं गणनायकम् चतुर्भुजाय चन्द्रार्धवलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वरदाभयहस्तिने विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् रक्तपुष्पप्रियं देरं रक्तचन्दनलेपनम् रक्ताम्बरधरं शान्तं भजे सिद्धिनायकम् यस्य स्मरणमात्रेण विघ्नाः सर्वे प्रणश्यति तं वन्दे गजहस्त्रं तु भक्तानाहिततारकम् मङ्गलं मङ्गलाधारं मङ्गलानं प्रदायकम् मङ्गलेशं महादेवं नमामि गणनायकम् भक्तवत्सलमाद्यं तं विश्ववन्द्यं सनातनम् सर्वसिद्धिप्रदं देवं वन्दे विघ्नविनाशनम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलाष्टकमेतत्त्वै महागणपतिप्रियम् यः पठेत् प्रातरुत्थाय सर्वमङ्गलमाप्नुयात् श्रीगणेशाय नमस्तुभ्यं सर्वकार्यप्रसिद्धये प्रसीद परमेशानं भक्तानां वरदो भव गजाननाय गाङ्गेयः सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलम् नागयत्योपवी
शीघ्रं सर्वकायेषु सर्वकं शसौ तमेव विद्धि सिद्धिविनायकं देवं भक्तानुग्रहकारकं सर्वविघ्नहरं शान्तं सर्वसौख्यप्रदायकम् लम्बोदरं महावीरम् एकदन्तं कृपानिधिं मोदकप्रियमीशानं भजेऽहं गणनायकम् गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशाय स्तु मङ्गलम् नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् गौरीपुत्रं दयासिन्धुं शिवानन्दप्रवर्धनं भक्तरक्षापरं नित्यं वन्दे विघ्नविनाशनम् सिद्धिबुद्धिप्रदातारं विद्याविजयदायकम् मङ्गलं मङ्गलाधारं नमामि गणनायकम् इभवक्त्राय चेन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम् त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्याद्रविणं त्वमेव त्वमेव सर्वं मम देवदेव करुणासागरं देवं भक्ताभीष्टप्रदायकं विघ्नराजं महाप्राज्ञं वन्देऽहं गणनायकम् चतुर्भुजाय चन्द्रार्धवलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वरदाय वरदाभयहस्तिने विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् रक्तपुष्पप्रियं देरं रक्तचन्दनलेपनं रक्ताम्बरधरं शान्तं भजे सिद्धिनायकम् यस्य स्मरणमात्रेण विघ्नाः सर्वे प्रणश्यति तं वन्दे गजहस्त्रं तु भक्तानाहितकारकम् मङ्गलं मङ्गलाधारं मङ्गलानं प्रदायकम् मङ्गलेशं महादेवं नमामि गणनायकम् भक्तवत्सलमाद्यं तं विश्ववन्द्यं सनातनम् सर्वसिद्धिप्रदं देवं वन्दे विघ्नविनाशनम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलाष्टकमेतद्वै महागणपतिप्रियम् यः पठेत् प्रातरुत्थाय सर्वमङ्गलमाप्नुयात् श्रीगणेशाय नमस्तुभ्यं सर्वकार्य
नाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् चिद्गद्याय चिन्दादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चिष्टदायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रक्षिप्तामृतघटाय च सुरवृन्दनिषेवाय सुखदायास्तु मङ्गलम् नमो गजमुखश्रेष्ठ नमो विघ्नविनाशिनी नमो भक्तप्रियालैव नमः ज्ञानप्रदायिने तदीयं चरणं भाजं भक्तानां जीवनं कलम् सरमैव दैरश सर्वतो हं विनश्यति नन्वो हरदमस्तुभ्यो निर्वन्तनमोऽस्तिते विहाय तदमस्तुभ्यं सिद्धिवातानमोदमम् भगाकेयः स्वरैर्लिक्कं मरीयशं भक्तवत्सलं तिस्य सिद्धिर्भवीच्छीघ्रं सर्वकायेषु सर्वगं शासौ तनेव विघ्नहन्ता